सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं 4வது स्कन्दम् अथ 39 प्राचीनबर्हिरुवाच भगवंस्ते वचोऽस्माभिः न सम्यगवगम्यते कवयस्तद्विजानन्ति न वयं कर्म मोहिताः। नारद उवाच पुरुषं पुरञ्जनं विद्याध्यधे व्यनक्यात्मनः पुरम् एकदृत्रिचतुष्पादं बहुपादम् अपादकम् यो विज्ञाता हृतस्तस्य पुरुषस्य सखेश्वरः यन्न विज्ञायते पुंभिः नामभिर्वा क्रियागुणैः यदा जिगृक्षन् पुरुषः कात्स्येन प्रकृतेर्गुणान् नवद्वारं द्विहस्ताङ्घ्रिं तत्रामनुत साध्विति बुद्धिं तु प्रमदां विद्यान् ममाहम् इति यत्कृतं यामधिष्ठाय देहेऽस्मिन् पुमान् भुङ्क्ते क्षभिर्गुणान् सकाय इन्द्रियगणाः ज्ञानं कर्म च यत्कृतं सख्यस्तद्वृत्तयः प्राणः पञ्चवृत्तिर्यतो रगः बृहद्बलं मनोविद्याधे उभयेन्द्रियनायकम् पञ्चालः पञ्चविषया यन्मध्ये नवकं पुरम् अक्षिणी नासिके कर्णौ मुखं शिश्नगुधाविति द्वे द्वे द्वारौ बहिर्याति यस्तद्इन्द्रियसंयुतः अक्षिणी नासिके आस्यम् इति पञ्चपुरः कृताः दक्षिणा दक्षिणः कर्ण उत्तरा चोत्तरस्मृतः पश्चिमे इत्यदो द्वारौ गुदं शिश्नम् इहोच्यते कद्योताविर्मुखी छात्र नेत्रे एकत्र निर्मिते रूपं विभ्राजितं ताभ्यां विचष्टे चक्षुषेश्वरः नलिनी नालिनी नासे गन्धः सौरभ उच्यते घ्राणोऽवधूतो मुख्यास्यं विपणो वाग्रस विद्रसः आपनो व्यवहारोऽत्र चित्रमन्दो बहुधनं पितृहुर्दक्षिणः कर्ण उत्तरो देवः स्मृतः प्रवृत्तं च निवृत्तं च शास्त्रं पञ्चालसंहितं पितृयानं देवयानं श्रोत्रात् श्रुतधराद् व्रजेत् आसुरी मेढ्रमर्वाग्ध्वाः व्यवायो ग्रामीणां रतिः उपस्थो दुर्मदः प्रोक्तो निरृतिर्गुद उच्यते वैशसं नरकं पायुः लुब्धकोन्दौ तु मे शृणु हस्तपादौ पुमांस्ताभ्यां युक्तो याति करोति च अन्तःपुरं च हृदयं विशुचिर्मन उच्यते तत्र मोहं प्रसादं वा हर्षं प्राप्नोति तद्गुणैः यथा यथा विक्रियते गुणाक्तो विकरोति वा तथा ततोपद्रष्टात्मा तद्वृद्धिरनुकार्यते देहो रथस्विन्द्रियाश्वः संवत्सररयो गतिः द्विकर्मचक्रस्त्रिगुण ध्वजः पञ्चासबन्धुरः मनोरश्मिर्बुद्धिसूतो हृन्नीडो ध्वान्त्वकूभरः पञ्चेन्द्रियार्थप्रक्षेपः सप्तधातुवरूतकः आकूतिर्विक्रमो बाह्यो मृगतृष्णां प्रधावति
एकादशेन्द्रियचमूः पञ्चसूना विनोदकृते संवत्सरश्चण्डवेगः कालो येनोपलक्षितः तस्याहनेह गन्धर्वा गन्धर्व्यो रात्रयः संवृताः हरन्त्यायुः परिक्रान्त्या षष्ट्युत्तरशतत्रयम् कालकन्या जरा साक्षात् लोकस्तां नाभिनन्दति स्वसारं जगृहे मृत्युः क्षयाय यवनेश्वरः आदयो व्यादयस्तस्य सैनिका यवनाश्चराः भूतोपसर्गाशुरयः प्रज्वारो द्विविधो ज्वरः एवं बहुविधैर्दुःखैः दैवभूतात्मसम्भवैः क्लिश्यमानः शतं वर्षं देहे देहि तमोवृतः प्राणेन्द्रियमनोधर्मान् आत्मन् यद्यस्य निर्गुणः शेते कामलवान् ध्यायन् ममाहमिति कर्म कृते यदात्मानमविज्ञाय भगवन्तं परं गुरुं पुरुषस्तु विषज्येत गुणेषु प्रकृते स्वदृक् गुणाभिमानी स तथा कर्माणि कुरुते वशः शुक्लं कृष्णं लोहितं वा यथा कर्माभिजायते शुक्लात् प्रकाशभूयिष्ठात् लोकानाप्नोति कर्हिचित् दुःखोदर्कान् क्रियायासांस् तमः शोकोत्कटान् क्वचित् क्वचित् पुमान् क्वचिच्च स्त्री क्वचिन्नो भयमन्धधीः देवो मनुष्यस्तिर्यग्वा यथा कर्म गुणं भवः क्षुत्परीतो यथा धीनः सारमेयो गृहं गृहं चरन् विन्दति यद्दिष्टं दण्डमोदनम् एव वा तथा कामाशयो जीव उच्चावचपता भ्रमन् उपर्यदो वा मध्ये वा याति दिष्टं प्रियाप्रियम् दुःखेष्वेकतरेणापि दैवभूतात्महेतुषु जीवस्य न व्यवच्छेदः स्याच्चेत्तत्तत्प्रतिक्रिया यथा हि पुरुषो भारं शिरसा गुरुमुद्वहन् तं स्कन्धेन साधत्ते तथा सर्वाः प्रतिक्रियाः नैकान्ततः प्रतीकारः कर्मणां कर्म केवलं द्वयं ह्यविद्योपसृतं स्वप्ने स्वप्ने इवानघ अर्थे ह्यविद्यमानेऽपि संश्रुतिर्न निवर्तते मनसा लिङ्गरूपेण स्वप्ने विचरतो यताम् अतात्मनोऽर्थभूतस्य यतो नर्तपरम्परा संश्रुतिस्तद्व्यवच्छेदो भक्त्या परमया गुरौ वासुदेवे भगवती भक्तियोगः समाहितः सद्रीचिनेन वैराग्यं ज्ञानं च जनयिष्यति सोचिराधेव राजर्षे स्यादच्युतकथाश्रयः शृण्वतः श्रद्धधानस्य नित्यधा स्यादधीयतः यत्र भागवता राजन् साधवो विशदाशयाः भगवद्गुणानुकथन श्रवणव्यग्रचेतसः तस्मिन् महन्मुखरिता मधुभिच्चरित्र पीयूषशेषसरितः परितः स्रवन्ति ताये पिबन्त्यवितृषो नृपगाढकर्णैः तान्न स्पृशन्त्यशनदृड्भयशोकमोहाः
एतैरुपद्रुतो नित्यं जीवलोकस्वभावजैः न करोति हरेर्नूनं कथामृतनिधौ रतिम् प्रजापतिपतिः साक्षाद् भगवान् गिरिशो मनुः दक्षादयः प्रजाध्यक्षा नैष्टिकासनकादयः मरीचिरत्र्यङ्गिरसौ पुलस्त्यः पुलः क्रतुः भृगुर्वसिष्ठ इत्येते मदन्ता ब्रह्मवादिनः अद्यापि वाचस्पतयः तपो विद्यासमाधिभिः पश्यन्तोऽपि न पश्यन्ति पश्यन्तं परमेश्वरम् शब्दब्रह्मणि दुष्पारे चरन्त उरुविस्तरे मन्त्रलिङ्गैर्व्यवच्छिन्नं भजन्तो न विदुः परम् यदायमनुगृह्णाति भगवानात्मभावितः स जहाति मतिं लोके वेदे च परिनिष्ठिताम् तस्मात् कर्मसु बर्हिष्मन् अज्ञानाद्धर्तकाशिषु मार्तदृष्टिं कृता श्रोत्र स्पर्शिष्वस्पृष्टवस्तुषु स्वं लोकं न विदुस्ते वै यत्र देवो जनार्दनः आहुर्धूम्रधियो वेदं सकर्मकमतद्विदः आस्तीर्यदर्भैः प्राकग्रैः कात्स्न्येन क्षितिमण्डलम् स्तब्धो बृहद्वधान्मानि कर्मणा वैषि यत्परम् तत्कर्म हरितोषं यत् सा विद्या तन्मतिर्ययाम् हरिर्देहभृतामात्मा स्वयं प्रकृतिरीश्वरः तत्पादमूलं शरणं यतक्षेमो नृणां इह स वै प्रियतमश्चात्मा यतो न भयमन्वपि इति वेद स वै विद्वान् यो विद्वान् स गुरुर्हरिः नारद उवाच प्रश्न एवं हि संचिन्नो भवतः पुरुषर्षभ अत्र मे वदतो गुह्यं निशामय सुनिश्चितम् क्षुद्रञ्चरं सुमनसां शरणे मितित्वा रक्तं षडङ्घ्रिघनसामसुलुब्धकर्णम् अग्रे वृकानसुतृपो विघनय्ययान्तम् पृष्ठे मृगं मृगयलुब्धकभानभिन्नम् अस्यार्थः सुमनस्सधर्मणां स्त्रीणां शरणाश्रमे पुष्पमधुगन्धवत् क्षुत्रतमं काम्यकर्म विपाकजं कामसुकलवं जैह्व्योपज्ञादिविचिन्वन्तं मिथुनीभूय तदभिनिवेशितमनसं षडङ्घ्रिघनसामगीतवद् अतिमनोहरवनितादि जनाल्लापेषु अतितरामतिप्रलोभित कर्णमग्रे वृकयूतवद् आत्मन आयुर्हरतो अहोरात्रान्तान् काललवविशेषान् अविगणय्य गृहेषु विहरन्तं पृष्ठत एव परोक्षमनुप्रवृत्तो लुप्तगः कृतान्तो अन्तःशरेण यमिह परा विद्यते तमिमामात्मानमघोराजन् भिन्नहृदयं द्रष्टुमर्हसीति स त्वं विचक्ष्य मृगचेष्टितमात्मनोऽन्तः चित्तं नियच्छ हृदि कर्णधुनीं च चित्ते जयङ्गनाश्रममसत्तमयूतगातम् प्रीणीहि हंस शरणं विरमक्रमेण राजोवाच श्रुतम् अन्वीक्षितं ब्रह्मन् भगवान् यदभाषत
नैतज्जानन्त्युपाध्यायाः किं न ब्रूयुर्विदुर्यधि संशयोऽत्र तु मे विप्र सच्चिन्नस्तत्कृतो महान् ऋषयोऽपि हि मुह्यन्ति यत्र नेन्द्रियवृत्तयः कर्माण्यारभते येन पुमान् इह विहायतम् अमुत्राण्येन देहेन जुष्टानि स यदश्नुते इति वेदविदां वादः श्रूयते तत्र तत्रः कर्म यत्क्रियते प्रोक्तम् परोक्षं न प्रकाशते। नारद उवाच येनैवारभते कर्म तेनैवामुत्र तत्पुमान् भुङ्क्ते ह्यव्यवधानेन लिङ्गेन मनसा स्वयं शयानम् इममुत्सृज्य श्वसन्तं पुरुषो यथा कर्मात्मन्याहितं भुङ्क्ते तादृशेन तरेण वाम् ममैते मनसा यद्यधे असावहम् इति ब्रुवन् गृह्णीयात् तत्पुमान् राद्धम् कर्म येन पुनर्भवः यतानुमीयते चित्तम् उभयैरिन्द्रियैहितैः एवं प्राग्देहजं कर्म लक्ष्यते चित्तवृत्तिभिः नानुभूतं क्वचानेन देहेनादृष्टमश्रुतम् कदाचिदुपलभ्येत यद्रूपं यादृगात्मनि तेनास्य तादृशं राजन् लिङ्गिनो देहसम्भवम् श्रद्धत्स्वाननुभूतोऽर्थो न मनस्प्रष्टुमर्हति मन एव मनुष्यस्य पूर्वरूपाणि शंसति भविष्यतश्च भद्रन्ते तथैव न भविष्यतः अदृष्टमश्रुतं छात्र क्वचिन्मनसि दृश्यते यथा तथानुमन्तव्यम् देशकालक्रियाश्रयम् सर्वे क्रमानुरोधेन मनसीन्द्रियगोचराः आयान्ति वर्गशो यान्ति सर्वे समनसो जनाः सत्त्वैकनिष्ठे मनसि भगवत्पार्श्ववर्तिनि तमश्चन्द्रमसि वेदम् उपरज्यावभासते नाहं ममेति भावोऽयं पुरुषे व्यवधीयते यावद्बुद्धिमनोक्षार्थ गुणव्यूहो ह्यनादिमान् सुप्तिमूर्छोपतापेषु प्राणायन विघाततः नेहदेहमिति ज्ञानम् मृत्युप्रज्वारयोरपि गर्भे बाल्योऽप्यपौषकल्याद् एकादशविधं तथा लिङ्गं न दृश्यते यूनः कुह्वां चन्द्रमसो यथा अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नेनर्थागमो यथा एवं पञ्चविधं लिङ्गं त्रिवृत् षोडश विस्तृतम् येष चेतनया युक्तो जीवयित्यभिधीयते अनेन पुरुषो देहान् उपादत्ते विमुञ्चति हर्षं शोकं भयं दुःखं सुखं चानेन विन्दति यथा तृणजलूकेयं नापयात्यपयाति च न त्यजेन्म्रियमाणोऽपि प्राग्देहाभिमतिं जनः यावदन्यं न विन्देत व्यवधानेन कर्मणां मन एव मनुष्येन्द्र भूतानां भवभावनम् यदाक्षैश्चरितान् ध्यायन् कर्माण्याचिनुते सकृते सति कर्मण्य विद्यायां बन्धः कर्मण्यनात्मनः अतस्तदपवादार्थं भज सर्वात्मना हरिम् पश्यंस्तदात्मकं विश्वं स्थितिद्युत्पत्त्यव्ययायतः। मैत्रेय उवाच
भागवतमुख्यो भगवान् नारदो हंसयोर्गतिम् प्रदर्श्य ह्यमुमामन्त्र्य सिद्धलोकम् ततो गमत् प्राचीनबर्हिराजर्षिः प्रजासर्गाभिरक्षणे आदिश्य पुत्रानगमत् तपसे कपिलाश्रमम् तत्रैकाग्रमणा वीरो गोविन्दचरणाम्बुजम् विमुक्तसङ्गोन् भजन् भक्त्या तत्साम्यतामगात् एतदध्यात्मपारोक्ष्यम् गीतम् देवर्षिणानघ यश्रावयेद्य शृणुयात् सलिङ्गेन विमुच्यते एतन्मुकुन्द यशसा भुवनम् पुनान्नम् देवर्षिवर्यमुखनिःसृतमात्मशौचम् यः कीर्त्यमानमधिगच्छति पारमेष्ट्यम् नास्मिन् भवे भ्रमति मुक्तसमस्तबन्धः अध्यात्मपारोक्ष्यम् इदम् मयाधिगतमद्भुतम् एवं स्त्रियाश्रमः पुंसः छिन्नो मुत्र च संशयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेयसंवादे प्राचीनबर्हिर्नारद संवादो नाम 19 सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।